सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिवारणं सर्वशत्रुनिवारणं नानारत्नसमायुक्त कुण्डलादिविराजितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थे गिरौ सदा तुङ्गाम्बोधि तरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादि नैवेद्यैः पञ्चखाद्यैश्च शक्तितः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्या धनार्थे लभते धनम् सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवं यः करोत्यत्र संदेहं स याति नरकं ध्रुवं లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్కి సబ్స్క్రైబ్ చేసుకోవటం మర్చిపోకండి.